इयं शुभावार्ता संचिका संख्या 31 प्रवाचकः गवीशद्विवेदी सकारात्मक भावैः सह संयोगं नकारात्मक भावैश्च सह वियोगं कारयति योगः स्वस्थ सुदीर्घ जीवनाय सकले संसारे स्वीक्रियमाणः अपि अस्ति सकल रोग नाशकः भवति अयं योगः योगासनाभ्यासेन महान्तः अपि रोगाः अपक्षीयन्ते लोकचर्चितं प्रसिद्धञ्च उदाहरणमस्ति सौद्यरब देशस्य प्रथम योग प्रशिक्षिका नौफ मरवई महोदया रूपम् दीर्घकालं यावत् एषा लूपस कर्करोगाभ्यां ग्रस्ता आसीत् विविधौषधि प्रयोगेन अपि यदा अनया लाभः न अवाप्तः तदा योगाभ्यासार्थं सिद्धा अभवत् परं तस्मिन् काले सौद्यरब देशे तु योग शिक्षकम् एव न प्राप्तवती अनन्तरं सा महता यत्नेन योगासनानि अभ्यस्य स्वास्थ्यलाभं प्राप्तुं सफला जाता तस्याः कथनं यत् योगेन न केवलं शरीरं अपि तु मनः अपि दृढं भवति मनोविकारापहारी चित्तशान्तिप्रदश्च अस्ति योगः नौफ मरवई सौद्यरब देशस्य शासकान् क्रीडा प्राधिकरणस्य अध्यक्षञ्च वारं वारं विनिवेद्य क्रीडारूपेण योगं समुपस्थापितवती अपि 18,000 च वर्षे भारतप्रशासनेन नौफ मरवई महोदया पद्मश्रीः इत्यनेन बहुमानेन सभाजिता दशकद्वयात् नित्यं योगासनाभ्यासं कृत्वा रोगान् पराजय पथं प्रापय्य सा न केवलं स्वजीवनम् अपि तु यथा संभवं सकल जीवनं संरक्षितुम् अधुना सौद्यरबदेशवासिनः अपि योगासनाभ्यासाय सततं प्रेरयति इति तु नूनं शुभा वार्ता।